श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकसप्ततितमः सर्गः। स्वबलं व्यतितं दृष्ट्वा तुमुलं लोमहर्षणं, भ्रातृं शनिहतान् दृष्ट्वा शक्रतुल्यपराक्रमान्, पितृव्यौ चापि सन्दृश्य समरे सन्निपातितौ, युद्धोन्मत्तं च मत्तं च भ्रातरौ राक्षसोत्तमौ। चुकोपच महातेज ब्रह्मदत्तवरो युधि, अतिकायोद्रिका संकाशो देवदानवदर्पः, सभास्कर सहस्रस्य संघातमिव भास्वरम्, रथमारुह्य शक्रारीर् अभिदुद्राव वानरान्, विस्फार्य तदा चापं किरीटी मृष्टकुण्डल, नाम संश्रावयामास ननाद च महास्वनम्, तेन सिंहप्रणादेन नाम विश्रावणेन च ज्याशब्देन च भीमेन त्रासयामास वानरान्। ते दृष्ट्वा देहमा माहात्म्यं कुम्भकर्णोऽयमुद्दितः, भयार्ता वानरा सर्वे सश्रयन्ते परस्परं, संश्रयन्ते परस्परं, ते तस्य रूपमालोक्य यथा विष्णोस्त्रिविक्रमे, भयाद्वानरयोद्धास्ते विद्रवन्ति ततस्ततः। तेति कायम् समासाद्य वानरा मूढचेतसः, शरण्यं शरणं जग्मुर्लक्ष्मणाग्रजमाहवे, ततोतिकायं काकुस्थो रतस्थं पर्वतोपमं, ददर्श धन्विनं दूरात् गर्जन्तं कालमेघवन्। सतं दृष्ट्वा महाकायं राघवस्तु सुविस्मितः, वानरान् सान्त्वयित्वा च विभीषणमुवाचः। कोसौ पर्वत संकाशो धनुष्मान् हरिलोचनः, युक्ते हयसहस्रेण विशाले स्यन्दने स्थितः, ययेश निशितै शूलै सुतीक्ष्णै प्रासमोतरै प्रासतोमरैः, अर्चिष्मद्भिर्वृतो भाति भूतैरिव महेश्वरः, कालजिह्वा प्रकाशाभिर्ययेशो येषोऽभिविराजते, आवृतो रथशक्तिभिर्विद्युद्भिरिवतो यदः, धनुंषि चास्य सज्जानि हेमपृष्ठानि सर्वशः, शोभयन्ति रथश्रेष्ठं चक्रचापं चक्रचापमिवाम्बरम्, स एष रक्षसार्दूलो रणभूमिं विराजयत्, अभ्येति रतिनां श्रेष्ठो रतेनादित्यवर्चसा, ध्वजशृङ्ग प्रतिष्ठेन राघुनाभिर्विराजते, सूर्यरश्मि प्रभैर्बाणैर् दिशो दश विराजयन्, त्रिनतं मेघनिर्गातं हेमपृष्ठमलङ्कृतं, शतकृतधनुः प्रख्यं धनुश्चास्य विराजते, सद्वज सपताकश्च सानुकर्षो महारथः, चतुस्सादिशया समायुक्तो मेघस्तनित निःस्वनः, विंशति दर्श चाष्टौ च तूनास्य रथमास्थिताः, कार्मुकानि च भीमानि ज्याश्च काञ्चन पिङ्गलाः, द्वौ च खड्गौ च पार्श्वस्थौ प्रदीपौ पार्श्वशोभितौ, चतुर्हस्तस्मरुज्जितो व्यक्तहस्तदशायतौ, रक्तकण्ठगुणो धीरो महापर्वतसन्निभः, कालकालमहावक्त्रो मेघस्यैव भास्करः, काञ्चनाङ्गदनद्दाभ्यां भुजाभ्यामेव शोभते, शृङ्गाभ्यामिव तुङ्गाभ्यां हिमवान् पर्वतोत्तमः, कुण्डलाभ्यां मुभाभ्यां च भाति वक्त्रं सुभीषणम्,
पुनर्वस्वन्तरागतः परिपूर्णो निशाकरः आचक्ष्व मे महाबाहो त्वमेनं राक्षसोत्तमं यं दृष्ट्वा वानरा सर्वे भयात विद्रुता दिशः सपृष्टो राजपुत्रेण रामेणामित तेजसा आचक्षे महातेज राघवाय विभीषणः दशग्रीवो महातेज राजा वैश्रवणानुजः भीमकर्मा महात्मा हि रावणो राक्षसेश्वरः तस्यासीद् वीर्यवान् पुत्रो रावण प्रतिमो बले वृद्धसेवी श्रुतिधर श्रुतिधर सर्वास्त्र विदुषाम्बर अश्वपृष्ठे नागपृष्ठे खड्गे धनुषि कर्षणे वेदे सान्त्वे च दाने च नये मन्त्रे च सम्मतः यस्य बाहुं समाश्रित्य लंका भवति निर्भया तनयं धान्यमालिन्या अतिकायमिमं विद्विदुः एतेन आराधितो ब्रह्मा तपसा भावितात्मना अस्त्राणि चाप्य वाप्तानि रिपवश्च पराजिताः सुरासुरैरवत् अवध्यत्वं दत्तमस्मै स्वयं भुवा एतच्च कवचं दिव्यं रतश्च रविपास्वरः एतेन शतशो देवा दानवाश्च पराजिताः रक्षितानि च रक्षांसि यक्षाश्चापि निषूदिताः वज्रं विष्टम्बितं तेन बाणैरिन्द्रस्य धीमता पाशसलिलराजस्य युद्धे प्रतिहतस्तथा यशोतिकायो बलवान् राक्षसा नाम नाम तर्षय तर्षभः सरावणसुतो धीमान् देवदान् अवदर्पः ततस्मिन् क्रियतां यत्नः क्षिप्रं पुरुषपुङ्गवः पुरा वानरसैन्यानि क्षयं नयति सायकैः ततोऽतिकायो बलवान् प्रविश्य हरिवाहिनीं विस्फारयामास धनुर्ननाद च पुनः पुनः तं भीम वपुषं दृष्ट्वा रतस्थं रतिनां वरम् अभिपेतुर्मात्मान प्रदानायेव नौकसः कुमुदो द्विविदो द्विविदो मैन्तो नीलशरभयेव च पादपैर्गिरिशृङ्गैश्च युगपत् युगपत् समभिद्रवन् तेषां वृक्षांश शैलांश शरैकनकभूषणैः अतिकायो महातेज चिच्छेदाश्रविदाम्बर तान् शैव सर्वान् स हरिच्छ शरै सर्वाय सै बली विव्यादाभिमुखान् संख्ये भीमकायो विशारद तेर्दिता बाणवर्षेण भिन्नगात्रा पराजिताः नशे कुरतिकायस्य प्रतिकर्तुं महाहवे तत्सैन्यं हरिवीराणां त्रासयामास राक्षसः मृगयूतमिव क्रुद्धो हरिर्यौवनदर्पितः स राक्षसेन्द्रो हरियूतमध्ये नायुध्यमानं निजगानकं चीत् उत्पत्य रामं स धनुष्कलापि सगर्वितं वाक्यमिदं बभाषे रते स्थितोऽहं शरचापपाणि न प्राकृतं कञ्चन योधयामि यस्यास्ति शक्तिर्व्यवसाय युक्तो ददातु मे शीघ्रमिहाद्य युद्धं तत्तस्तवाक्यं ब्रुवतो निशम्य चुक्कोप सौमित्रिरमित्रहन्त अमृष्यमानश्च समुत्पपात जग्राचापं च ततस्मयित्वा क्रुद्ध सौमित्रिरुत्पत्य तूनदाक्षिप्य सायकं पुरस्तादधिकायस्य विचकर्ष महद्धनुः पूरयन्तमहीं सर्वमाकाशं सागरं दिशः ज्याशब्दो लक्ष्मणस्योगस्त्रासयन् रजनीचरान्
सौमित्रे सौमित्रे शाप निर्घोषं श्रुत्वा प्रतिभयं तदा विशिष्म्ये विशिष्म्ये महातेजा राक्षसेन्द्रात्मजे राक्षसेन्द्रात्मजो बली तदातिकाय कुपितो दृष्ट्वा लक्ष्मणमुत्थितम् आदाय निशितं बाणम् इदं वचनम् अब्रवीत् बालस्त्वमसि सौमित्रे विक्रमेश्व विचक्षणः गच्छ किं कालसङ्काशं मां योदयितुमिच्छसि नहि मद्बाहु सृष्टानां बाणानां हितवानपि सोढुमुत्सहते वेगम् अन्तरिक्षमतो महि सुखप्रसुप्तं कालाग्निर् विबोधयितुमिच्छसि न्यस्य चापं निवर्तस्य प्राणान् न जहि मद्गतः अथवा त्वं प्रतिस्तब्धो न निवर्तितुमिच्छसि तिष्ठ प्राणान् परित्यज्य गमिष्यसि यमक्षयं पश्य मे निशितान् बाणान् रिपुदर्पनिषूदनान् ईश्वरायुध सङ्काशान् तप्त काञ्चन भूषणान् एष ते सर्पसङ्काशो बाणः पास्यति शोणितं मृगराज इव क्रुद्धो नागराजस्य शोणितम् इत्येवमुक्त्वा संक्रुद्धः शरं धनुषि सन्ददे श्रुत्वातिकायस्य वचः सरोषं सगर्वितं संयति राजपुत्रः स संचुकोपति कोपाति बलोस्मनस्वी उवाच वाक्यं च ततो बृहच्छ्रीः न वाक्यमात्रेण भवान् प्रदानो न कत्तनात् पुरुषो भवन्ति मयि स्थितो धन्विनि बाणपाणौ निदर्शय स्वात्मबलम् आत्मबलं दुरात्मन् कर्मणा सूचयात्मानं न विकर्तितुमर्हसि पौरुषेण तु यो युक्तः स तु शूर इति स्मृतः सर्वायुधसमायुक्तो धन्वी त्वं रथमास्थितः शरैर्वा यदिवाप्यस्त्रैर्दर्शयस्व पराक्रमं ततः शिरस्ते निशितै पातयिष्याम्यहं शरैः मारुतकालसंयुक्तं वृन्दातालफलं यथा अद्य ते मामका बाणास्तप्त काञ्चन भूषणाः पास्यन्ति रुधिरं गात्रात् रणशल्यान्तरो रोत्थितं बालोऽयमिति विज्ञाय न चावज्ञातुमर्हसि बालो वा यदि वा वृद्धो मृत्युं जानीहि संयुगे बालेन विष्णुना लोकास्त्रयस् श्रान्ता श्रीविक्रमैः लक्ष्मणस्य वच श्रुत्वा हेतुमत्परमार्थवत् अतिकाय प्रचुक्रोध बाणां चोत्तममाददे ततो विद्याधरा भूता देवदैत्या महर्षय गुह्यकाश्य महात्मानस् तद्युद्धं ददृशुस्तदा ततोऽतिकाय कुपितस् चापमारोप्य सायकं लक्ष्मणाय प्रचिक्षेप संक्षिपन्निव चाम्बरं तमापतन्तं निशितं शरमाशी विशोपमम् अर्धचन्द्रेण निच्छेद लक्ष्मण परवीरः तं निकृतं शरं दृष्ट्वा कृतभोगमिवोरगम् अतिकायो भृशं क्रुद्धः पञ्चबाणान् समाददे तान् शरान् संप्रचिक्षेप लक्ष्मणाय निशाचरः तानप्राप्तान् शतैर्बाणैर्चिच्छेद भरतानुजः सतान् चित्वा शितैर्बाणैः लक्ष्मण परवीरः आददे निशितं बाणं ज्वलन्तमिव तेजसा तमादाय धनुश्रेष्ठे योजयामास लक्ष्मणः विचकर्ष
च वेगेन विससर्ज च सायकम् पूर्णायत विसृष्टेन शरेण तप पर्वण नत पर्वणा ललाटे राक्षसश्रेष्ठ माजगान स वीर्यवान् सललाटे शरो मग्नस्तस्य भीमस्य रक्षसः ददृशे शोनिते नो नाक्त पन्नगेन्द्र इवाचले राक्षस प्रचकम्पेत लक्ष्मणेषु प्रपीडितः रुद्रबाणः हतं घोरं यथा त्रिपुर गोपुरम् चिन्तयामास चाश्वस्य विमृश्य च महाबल साधुबाननिपातेन श्लाघनीयोऽसि रे मेरुपुः विधायैवं दिवार्यास्तं दिवार्यास्यं विनम्य च महाभुजो सरतोत्पस्तामास्ताय रथेन प्रचचारः एकं त्रीन् पञ्च सप्तेति सायकान् राक्षसर्षभः आददे सन्धदेवापि विचक् कर्षोत्सम ससर्ज च देवाना काल संकाश राक्षसेन्द्र धनुश्युता हेम पुंकार विप्रख्याश चक्रुदीप्त मिवांबरम ततस्तान राक्षस सृष्टान शरौगान राघवानुज असंभ्रांत प्रचिच्छेद निशितैर् बहुभिशरैः तान् शरान् युधि संप्रेक्ष विकृतान् रावणात्मजः चुकोपति त्रिदशेन्द्रादिरारिर्जग्राह निशितं शरं ससङ्गाय महातेजस्तम्भानं सह सोत्सृजं तेन सौमित्रिमायान् मया जगान तपस्तनास्तनान्तरे अतिकायेन सौमित्रिस्ताडिता ताडितो युधि वक्षसि शुश्रावरुधिरं तीव्रं पदं मत्त इव द्विपः सचकार तदात्मानं विशल्यं सहसा विभुः जग्राह च शरं तीक्ष्णम् अस्त्रेणापि ममाददे समाददे अग्नेयेन तदास्त्रेण योजयामास सायकं सज्जज्वाल तदा भानु धनुश्चास्य तदात्मनः अतिकायोतिते चस्वी रौद्रमस्त्रं समादते तेन बाणं भुजङ्गाभं हेमपुङ्गमयोजत् मयोजयत् तदस्त्रं ज्वलितं घोरं लक्ष्मणशरमाहितम् अतिकायाय चिक्षेप कालदण्डमिवान्तकः अग्रेयास्त्रभिसंयुक्तं दृष्ट्वा बाणं निशाचरः उत्ससज्ज तदा बाणं रौद्रं सूर्योस्त्रयोजितं तावुभावं वम्बरे बाणान् बाणावन्योन्यमभिजघ्नतुः तेजसा सम्प्रदीप्ताग्रे क्रुद्धाविव भुजङ्गमौ तावन्योन्यं विनिर्हदह्यापेततु पृथिवीतले निरर्चिषौ भस्मकृतौ नभ्राजेन शरोत्तमौ तावुभौ दीप्यमानौ स्म नभ्राजेते महीतले ततोतिकाय संक्रुद्धस् त्वाष्ट्रमैशीकसुत्सृजम् तीकमुत्सृजं ततश्चिच्छेद सौमित्रीर् अश्रमैन्द्रेण वीर्यवान् ऐशीकं निहतं दृष्ट्वा कुमारो रावणात्मजः याम्येनास्त्रेण संक्रुद्धो योजयामास सायकं ततस्तदस्त्रं चिक्षेप लक्ष्मणाय निशाचरः वायव्येन तदस्त्रेण निजगान स लक्ष्मणः अतैनं शरधाराभिर्धारभिरिव तोयदः अभ्यवशत संक्रुद्धो लक्ष्मणो रावणात्मजम् तेतिकायं समासाद्य कवचे वज्रभूषिते भग्नाग्रशल्या सहसा पेतुर्बाणा महीतले तान् मेधानभि संप्रेक्ष्य लक्ष्मणः परवीरः अभ्यवशेत्
वर्षते बाणानां सहस्रेण महायशाः वृष्यमानो बाणौ गैर् अतिकायो महाबलः अवद्य कवच संख्ये राक्षसो नैव विव्यते शरं चाक्षी विशाकारं लक्ष्मणाय व्यपासृजत् सतेन विद्ध सौमित्रीर् मर्मदेशे शरेणः मुहूर्तमात्रं निस्संज्ञे ह्यभवत् शत्रुतापनः ततः संज्ञामुपालभ्य चतुर्भिः सायकोत्तमैः निजगानहयान् सङ्ख्ये सारथिं च महाबलः ध्वजस्योन्मथनं कृत्वा शरवर्षैरभि अरिन्दम असम्भ्रान्त स सौमित्रिस्तान् शरानपि तु लक्षितान् मुमोच लक्ष्मणो बाणान् वधार्थं तस्य रक्षसः न शशाकरुजं कर्तुं युधि तस्य नरोत्तमः अतै नमभ्यु उपागम्य वायुर्वाक्यमुवाचः ब्रह्मदत्तवरोहेश अवद्य कवचावृतः ब्राह्मेणास्त्रेण भिन्त्येनमेष वद्यो हि नान्यताम् अवद्य एष हन्येषामस्त्राणां कवची बली ततस्तु वायोर्वचनं निशम्य सौमित्रिरिन्द्र प्रतिमानवीर्य समाददे बाणमथोग्रवेगम् तं ब्राह्ममस्त्रं सहसा नियुज्य तस्मिन् वरास्त्रे तु नियुज्यमाने सौमित्रिणा बाणवरे क्षिताग्रे दिशश्च चन्द्रार्कमहाग्रगाश् महाग्रहाश्च नभश्च तत्रासरला सचोवी तं ब्राह्मणोऽस्त्रेण नियुज्य चापे शरं सपुङ्गं यमदूतकल्पं सौमित्रिरिन्द्रारिसुतस्य तस्य ससर्ज बाणं युधि वज्रकल्पं संलक्ष्मणो मृष्ट विवृद्ध वेगम् समापतन्तं श्वसनोग्रवेगं सपर्णवज्रोत्तमचित्रपुङ्गं तदाधिकाय समरे ददर्श तं प्रेक्षमानसहसाधिकायो जगानबाणैः निशितैरनेकैः ससायकस्तस्य भूषणैर्वेगस्ततातिवेगेन जगामपार्श्वम् तमागतं प्रेक्ष्य तदातिकायो बाणं प्रतीप्तान्तककालकल्पं जगानशक्त इष्टिगता कुटारै शूलै शैरश्चाप्य विपन्न चेष्टः तान्यायुधान्ययुद्धवित विग्रहाणि मोघानि कृत्वा स शरोग्निदीपः प्रगृह्य तस्यैव किरीटजुष्टं तदातिकायस्य शिरोजहार तच्छिरशशिरस्त्राणं लक्ष्मणेषु प्रमर्दितं पपात सहसा भूमौ शृङ्गं हिमवतो यथा तं भूमं पतितं दृष्ट्वा विक्षिप्ताम्बरभूषणं बभूवुर्व्यथिता सर्वे हतशेषा निशाचराः ते विषण्णमुखादीना प्रहारजनितश्रमाः विनेदुरुच्छै बहवः सहसा विस्वरैस्वरैः ततस्तत्परितो याता निरपेक्षा निशाचराः पुरीमभिमुखा भीता द्रवन्तो नायके हते प्रहर्षयुक्ता बहवत्सु वानरा प्रफुल्ल पद्म प्रहर्षयुक्ता बहवस्तु वानरा प्रफुल्ल पद्म प्रतिमाननास्तदा अपूज्य लक्ष्मण मिष्टभागिनीं हतेरिपौ भीमपले भीमबले दुरासदे अतिबलमतिकाय कल्पं युधि विनिपात्य स लक्ष्मण प्रहृष्टः त्वरितमथ तदा स रामपार्श्वं
कपिनिवहैश यसुपूजितो जगाम इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकसप्ततितमः सर्गः।